तवरण परमनेत्र सुवायवदन दण्ड सोपे समाना दण्डकमण्डल

त्वां वाद्यं स्वर्ण्यं यत्ने प्रतिष्ठतं वाद्यं पवित्रं परमं स्नानात् प्रतिक्रियतां श्रीसद्गुरु स्वामी समर्थमाराज देवताभ्यो नमः गृतस्नानं समर्पयामि गृतस्नानान्तरेण श्रुतो स्नानं समर्पयामि सकलपूजाते सर्व न पुष्पम समर्पयामि शेषोम चरते प्रातरां पुरवाक् नमस्कारम करोमि ओ ब्रह्मोलाधारसिद्धोसनिच्छम ब्रह्मशक्तिद्रात्मकां ब्रह्मयोगनादायनिरिच्छम चम ब्रह्मा चम विष्णु चम रुद्रा चम मित्रा चम अम्बे चम वायु चम सूर्य चम चंद्रमा चम ब्रह्मा पर्वतरम् गणादि पर्वम् चार व्रादि जदनंदरम् अनुस्वारा परदरार दिलज्ञम् तारेनरुचरम् एकत्वामनुस्वारोपम् गदारापर्�

सद्गुरु स्वामी समर्थमाना देवताव्यो नमः प्रार्थना पूर्व नमस्कारं करोमि हरि ओं तस्य हरिः ओं तस्य हरि ओं तत्स